ॐ पवित्रैषवर्णभूषविद्युत्सवोत्पन्नमथेन्द्रेण पवित्रेण सुरस्य रश्मिदेवीरभोग्रिभुभोग्रिभुभोग्रिममदैकनायकताक्रियाज्ञपतिकुशतान्तिकं सन्नदैरीरायष्टयापो भवन्तु विदाय पाय सयुरपि श्रवन्तु न तीलोषि समदत्तभोषभो देवनिर्मिता रत्नवाक्यवीर्तशोधाय प्रियद्रिलोकपीणा हीना सहायवोषि वयस्मदोषे परार्थिदेव सन्तरित्याय पृथिवीका सुशान्तलोक पितृसदनामसि। ॐ श्री सते लक्ष्मीश्च पत्न्या बाहु रात्रे पार्श्वे नक्षत्राणि युववासिन व्यर्थमैषाणमैषाण सर्वलोकमैषाण मनद्वारादुरादर्श नित्यपुष्टिकरिषणमेश्वरे सर्वभूतानां तामिहोपये श्रियं गन्धं समर्पयामि। अच्छन्नमुदन्त एव प्रियादु सदा शवानुभो इष्टयमति योजानन्दतिरिहरि। ॐ यदेवादिभिर्देव स्वस्वमावयमनिर्माता तस्मादेन विश्वमुञ्चत्वमासा। ॐ इति देव यदि नक्तमेन च कृमावयं वायुर्मा तस्मादेन विश्वमुञ्चत्वमासा। ॐ अवद्रो पवित्रो वा सर्वस्तु गतो विवाय स्मरेत् पुण्डरीकाक्षसभायं अन्तरो शुचि पुण्डरीकाक्ष पुनातुः पुण्डरीकाक्ष पुनातुः। अपशीरं कुशग्राही दयस्तदा सीता ततश्चैव यष्टाङ्गुर्गप्रकृतिदा दुर्भङ्कुरान् समर्पयामि कुशान् समर्पयामि कुशान् समर्पयामि कुशान् समर्पयामि यवान् समर्पयामि यवान् समर्पयामि तिलान् समर्पयामि चन्दनं समर्पयामि चन्दनं समर्पयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि पुष्पाणि समर्पयामि। ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी पूजाकाले समारये। ॐ तं सागर त्वन्नो विष्णुना विगते करे नमन्ते सर्वदेवास्तु पाञ्चजन्य नमस्तुते। संगाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि गन्धाक्षतपुष्पाणि समर्पयामि गन्धाक्षतपुष्पाणि समर्पयामि। आगमातु दैवानां गमनात् राक्षसं कुरु घण्टे महानदौ देवता तनसन्निधौ घण्टाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि। ॐ पवित्रेषु गहनवो सवितुर्प्रसव उत्पन्नमसीन्द्रेण पवित्रेण सूर्यस्य रश्मिभिः। ॐ श्रीमन्महागणाधिपतये नमः। इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वास्तुदेवताभ्यो नमः, लक्ष्मीनारायणाभ्यो नमः, उमा महेश्वराभ्यो नमः, वाणीधरगर्वाभ्यो नमः, सतीपुरन्दराभ्यो नमः, मातापितृचरणकमलेभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। निर्विघ्नमस्तु। सुमुखश्चैव दन्तश्च कपिलो गजगणकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रगतगणाध्यक्षो बालचन्द्र गजाननाद्वाय नामानि अपठ्येषु शृणुदाय। विद्यारम्भे विवाहस्य प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। ॐ गणेशाम्बिकाभ्यां नमः। गणेशाम्बिकाभ्यां नमः। हरि ओम हरि ओम तत्सत् ओम तत्सत् ओम तत्सत् ओम विष्णु ओम विष्णु ओम विष्णु। श्रीमद्भागवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य सकल जगत् श्रीश्रीगायणो ब्राह्मणो द्वितीय परार्धे श्रीश्वेतवराहकल्पे सप्तमे वैवस्व मन्वन्तरे अष्टविंशतितमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे श्यामाबाद पर्वते गणेवालदेशे गंगादेशे उत्तरकोणे गण्डे कौशिकी प्रदेशे श्रीमद्विष्णु प्रजापति क्षेत्रे अंतर्गत पाशुपत क्षेत्रे पशुपति पश्चिम दिग्भागे गण्डूल प्रदेशे काश्य पुण्यभौ बिन्दवासिनी देवता शरणे काश्य पुण्यभौ बिन्दवासिनी देवता शरणे सिद्धार्थी नामक संवत्सरे श्री सूर्य दक्षिणायने श्री सूर्य दक्षिणायने शरद ऋतौ अस्मिन् कार्तिक मासे कार्तिक कृष्ण पक्षे कार्तिक कृष्ण पक्षे कार्तिक कृष्ण पक्षे कार्तिक कृष्ण पक्षे। अमावस्यतिथौ शर्म मम गृहे मम महा अलक्ष्मी परिहार द्वारा लक्ष्मी प्रसाद धन धान्यादि सुख समृद्धि प्राप्ति सुरसरम विविध मनोवांछित फल प्राप्त सुख रात्रा यथाविधितोपचार श्री महालक्ष्मी पूजनहं करिष्ये बोधिपनारायणः यः गच्छ इह तिष्ठ यावत् पूजा करोमि तावत् तं स्वस्तिरूपव मम पूजा गृहाण पाद्यं समर्पयामि दीपनारायण नमः अर्घ्यं समर्पयामि दीपनारायणाय नमः आचमनीयं समर्पयामि दीपनारायणाय नमः आचमनीयं समर्पयामि दीपनारायण नमः इदं लेपनं चन्दनं समर्पयामि दीपनारायणाय नमः यक्षतान् समर्पयामि दीपनारायण नमः तिलान् समर्पयामि दीपनारायणाय नमः यवान् समर्पयामि दीपनारायणाय नमः यवान् समर्पयामि दीपनारायणाय नमः पुष्पाणि समर्पयामि दीपनारायण नमः यवान् समर्पयामि दीपनारायणाय नमः। ओम शुभं भवतु कल्याणम् आरोग्य धन संपदा मम शत्रु विनाशाय दीपज्योति नमस्तुते दीपनारायणाय नमः। ओम भो वरुणः ओ वरुणा इह गच्छ इह तिष्ठ यावत् पूजा करोमि तावत् तं सुस्थिरो भव सुप्रसन्नो वरदो भव सुप्रसन्नो वरदो भव सुप्रसन्नो वरदो भव सुप्रसन्नो वरदो भव। पाद्यं समर्पयामि वरुणदेवाय नमः अर्घ्यं समर्पयामि वरुणदेवाय नमः अर्घ्यं समर्पयामि वरुणदेवाय नमः आचमनीयं समर्पयामि वरुणदेवाय नमः पञ्चामृतं समर्पयामि वरुणदेवाय नमः शुद्धोदकस्नानं समर्पयामि वरुणदेवाय नमः इदं लेपनं चन्दनं समर्पयामि वरुणदेवाय नमः अक्षतान् समर्पयामि वरुणदेवाय नमः तिलान् समर्पयामि वरुणदेवाय नमः यवान् समर्पयामि वरुणदेवाय नमः पुष्पाणि समर्पयामि वरुणदेवाय नमः सेन्दुरम् अविरचूर्णं समर्पयामि वरुणदेवाय नमः तान् समर्पयामि वरुणदेवाय नमः। वो वरुण पूजितोषि क्षेमस्व कलशस्य मुखे विष्णुकण्ठे रुद्र समासितो मृत सथितो वर्मा मध्यमा त्रिगुणासुधा क्वचन्तु सागरा सप्त सप्तदीप वसुन्धरा ऋग्वेदोते यजुर्वेद सामवेद तर्मण अङ्गश्च सहिता सर्वे कलशन्तु समाश्रितः। ओम भो देवदानव संवादे मत्यमानव महाददौ उत्पन्नोऽसि तदा कुम्भस्य किञ्च उत्पन्नोति कुम्भो विघृतो विघ्नाशय त्वयितो सर्वतीर्थानि देवस्य त्वयि त्वयिते चान्ति भूतानि त्वयि प्राणप्रदेता शिव स्वयं तमेवासि विष्णुतं च प्रजापति आदित्यो वसुवो रुद्र विश्वदेव सपत्रिका त्वयि तिष्ठन्ति सर्वेऽपि यत कामफलवरदा त्वत्प्रसादमिमं यज्ञं कर्तुर्महे जलद्भव सन्निधं कुरु देवेश प्रसन्नो भव सर्वदा। पुष्पाञ्जलिं समर्पयामि कलशादिदात्रे सकलदेवेभ्यो नमः। ओम भो गणपतिः भो गण माथि राखिदिन्छ। भो गणपते इह गच्छ इह तिष्ठ यावत् पूजा करोमि तावत् तं सुस्थिरो भव सुप्रसन्नो वरदो भव। आसनं समर्पयामि गणाधिपाय नमः। पाद्यं समर्पयामि गणाधिपाय नमः। पाद्यं समर्पयामि गणाधिपाय नमः। अर्घ्यं समर्पयामि गणाधिपाय नमः। आचमनीयं समर्पयामि गणाधिपाय नमः। पञ्चामृतं पञ्चामृतं समर्पयामि गणाधिपाय नमः। शुद्धोदकस्नानं समर्पयामि गणाधिपाय नमः। शुद्धोदकस्नानं समर्पयामि गणाधिपाय नमः। वस्त्रं यज्ञोपवीतं समर्पयामि गणाधिपाय नमः। फलं मोदकं समर्पयामि गणाधिपाय नमः। फलं मोदकं समर्पयामि गणाधिपाय नमः। फलं मोदकं समर्पयामि गणाधिपाय नमः। ॐ वनस्पतिरसद्भूतो गन्धाभ्यो गन्ध उत्तमम् आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृहीतम् गणाधिपायै नमः। धूपं समर्पयामि, धूपं समर्पयामि, धूपं समर्पयामि, धूपं समर्पयामि गणाधिपायै नमः। दीपं तैलं च वर्तिसंयुक्तवर्णयतं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहं गणाधिपायै नमः। दीपं समर्पयामि, दीपं समर्पयामि, दीपं समर्पयामि। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। पुष्पाञ्जलिं समर्पयामि गणाधिपायै नमः। गणाधिपायै नमः। ॐ शुभवस्त्रपरिधानं मुक्तवाणी विभूषितं पङ्कजासनसंस्थानं स्मैरानन सरोरुहं शारदेन्दुकलाकान्ति स्निग्धाधत्रे नेत्रा चतुर्भुजं ध्यानं समर्पयामि महालक्ष्म्यं नमः। ॐ भूलक्ष्मी भूलक्ष्मी समागच्छ मम पूजां गृहाण मम गृहे सुस्थिरो सुप्रसन्नो भव। ॐ भूलक्ष्मी समागच्छ इदम् आसनं गृहाण सुस्थिरा भव। आलयं ते हि कथितं कमलालये विमले कमले अस्मिन् स्थिति त्वं कृपया कुरु। ॐ कमलये पाहि मां देवी स्वर्णसिंहासनं सुरं गृहाणेदं मया दत्तम् आसनं प्रतिगृहीतम् आसनं समर्पयामि। ॐ महालक्ष्म्यै नमः। ॐ महालक्ष्मी समागच्छं पद्मनामं पदादिहं सर्वोपचार पूजयं त्वदर्थ देवी संवृता आवाहनं समर्पयामि महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। शुभं वस्त्रं परिधानं मुक्तमणि विभूषितं पङ्कजासनसंस्थानं स्मैरानन सरोरुहवं शारदेन्दुकलाकान्ति स्निग्ध नेत्र चतुर्भुजं पद्मयुग्मं भययदं परव्यग्रकराम्बुजं ध्यानं समर्पयामि महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। अकर्पूरचन्दनविमिश्रितमेदतीयं गङ्गेयमुत्तममिदं सलिलं सुगन्धिं पाद्यं निवेदं निखिलाधारे पवित्रं प्रक्षालयामि भवदीय पदारविन्दं पाद्यं समर्पयामि महालक्ष्म्यै नमः। इन्दरे जगदाधारे जगत्पूज्य हरिप्रिये गृहाण दमया दत्तं गृहाण कुरु मां सदम् अर्घ्यं जलं समर्पयामि। ॐ महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। ॐ आचम्य जगदाधारे सिद्धिलक्ष्मी जगत्प्रिय चपले देवी ते दत्तं मुखमाचमनीयकम् आचमनीयं समर्पयामि महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। ॐ पयोदधिघृतं चौद्रं सीताय च समन्वितं स्नानं पञ्चामृतेनाद्य कुरु देवी दयानिधे पञ्चामृतं समर्पयामि। ॐ महालक्ष्म्यै नमः। महालक्ष्मी नमः। ॐ इदं तव महालक्ष्मी कर्पूरा गुरुमिश्रित तीर्थेभ्य सुसमानितं स्नानार्थं प्रतिगृहीतं सुगन्धस्नानं समर्पयामि। ॐ महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। ॐ सूक्ष्मतन्तुभवं वस्त्रं कला कौशेयकल्पितं लोकलज्जाहारं देवी गृहाण सुरसतमे वस्त्रं समर्पयामि। ॐ महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। ॐ ओम कजल तिलकान् कंकणं केशसाधीनं सिन्दूरं वेणीसूत्रं च सौभाग्यं प्रतिगृहीतं सौभाग्यद्रव्यं समर्पयामि। ओम महालक्ष्म्यै नमः। महालक्ष्मी नमः। ओम मलयाचल सम्भूतं धनसारं मनोहरं शीतलं बहुलामोदं चन्दनं प्रतिगृह्यतां चन्दनं समर्पयामि। महालक्ष्मी नमः। सिन्दूरम् ओम उदित्यादित्य सङ्काशं त्रीणां सीमान्तभूषणं विरलाङ्करणं दिव्यं सिन्दूरं प्रतिगृह्यतां सिन्दूरं समर्पयामि। महालक्ष्मी नमः। महालक्ष्मी नमः। नानापरिबलं द्रव्यै निर्मित चरणमुत्तमम् आरक्तनामकं दिव्यं सुगन्धि प्रतिगृह्यतम् आलक्तकं समर्पयामि। महालक्ष्मी नमः। यवान् शुभ्रान् तिलाश्चैव हरिदेह समुद्भवान् सर्वदेव प्रियान् देवी गृहाण परमेश्वरी यवतिलान् समर्पयामि। ओम महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। अचदासुराश्रय कुङ्कुमेन चरञ्जितान् मया निमित्तं भक्त्या गृहाण जगदीश्वर अच्युतान् समर्पयामि। अच्युतान् समर्पयामि। महालक्ष्म्यै नमः। ओम चञ्चत् परिमला मोदमत्तालिकुशङ्कुलम् आनन्देन नोत्पन्नं मद्मायं पद्मायं कुसुमं नमः। नानाविधं पुष्पाणि समर्पयामि। महालक्ष्म्यै नमः। महालक्ष्म्यै नमः। नाना सुगन्ध संयुक्तं नाना पुष्पविनिर्मितं मया निमित्तं माला गृहाण जगदीश्वर मालां समर्पयामि। ओम महालक्ष्म्यै नमः। महालक्ष्मी पुष्पं सारमिदं स्वच्छं सुगन्धि सुमनोहरं प्रदीतं सर्वलोकानां त्वं गृहाण सुरेश्वरी परिमल द्रव्यं समर्पयामि। महालक्ष्म्यै नमः। ओम श्रीयै नमः। महालक्ष्म्यै नमः। ओम लक्ष्म्यै नमः। ओम वरदायै नमः। ओम विष्णुपल्लै नमः। ओम क्षीरसागरवासिन्यै नमः। ओम हिरण्यरूपायै नमः। ओम सुवर्णमालिन्यै नमः। ओम पद्मवासिन्यै नमः। पद्मवासिन्यै नमः। ओम पद्मप्रियायै नमः। ओम मुक्तकलङ्कारण्यै नमः। ओम सूर्यायै नमः। ओम चन्द्रननायै नमः। ओम विश्वमूर्तये नमः। ओम मुक्त्यै नमः। ओम मुक्तिदायै नमः। ओम रिद्ध्यै नमः। रिद्ध्यै नमः। ओम समृद्ध्यै नमः। ओम तुष्टायै नमः। ओम पुष्टायै नमः। ओम धनेश्वर्यायै नमः। ओम श्रद्धायै नमः। ओम भोगिनायै नमः। ओम भोगदायै नमः। ओम दात्रायै नमः। ओम चपलायै नमः। पादौ पूजयामि। चञ्चलायै नमः। जानुनि पूजयामि। ओम कमलायै नमः। कटिं पूजयामि। कात्यायन्यै नमः। नाभिं पूजयामि। जगन्मात्रे नमः। जठरं पूजयामि। विश्ववल्लभायै नमः। वक्षं पूजयामि। कमलवासिन्यै नमः। नेत्रे पूजयामि। श्रियै नमः। शिरं पूजयामि। ओम अणन्यै नमः। ओम अग्नये ओम आमिन्यै नमः। दक्षिणे ओम गारिण्यै नमः। नैऋत्ये ओम लघिन्यै नमः। ओम पश्चिमे प्राप्त्यै नमः। प्राप्त्यै नमः। ओम वायव्ये प्रकाम्यायै नमः। उत्तरे ओम ईशितायै नमः। ईशाने ओम वसितायै नमः। ओम आद्यलक्ष्म्यै नमः। ओम आग्नेये ओम विद्यालक्ष्म्यै नमः। ओम सौभाग्यलक्ष्म्यै नमः। ओम अमृतलक्ष्म्यै नमः। ओम कामलक्ष्म्यै नमः। ओम वायव्यलक्ष्म्यै नमः। ओम भोगलक्ष्म्यै नमः। ईशान्य योगलक्ष्म्यै नमः। पूर्वादिगन्ध षोडश लक्ष्मी पूजा। ओम पूर्वं सर्व ओम सर्वलक्ष्म्यै नमः। सर्वलक्ष्म्यै नमः। सर्वलक्ष्म्यै नमः। ओम विश्वलक्ष्म्यै नमः। ओम भुवनलक्ष्म्यै नमः। ॐ राजलक्ष्म्यै नमः। ॐ मण्डललक्ष्म्यै नमः। ॐ गृहलक्ष्म्यै नमः। ॐ धनलक्ष्म्यै नमः। ॐ धान्यलक्ष्म्यै नमः। पुनः पूर्वे ॐ सनातनलक्ष्म्यै नमः। आग्नेये ॐ जनलक्ष्म्यै नमः। दक्षिणे खड्गलक्ष्म्यै नमः। नैऋत्ये वृद्धलक्ष्म्यै नमः। पश्चिमे घृतलक्ष्म्यै नमः। वायव्ये ज्ञानलक्ष्म्यै नमः। उत्तरे मोक्षलक्ष्म्यै नमः। ईशाने महालक्ष्म्यै नमः। धनदाय नमस्तुभ्यं निधि पद्मादिविपाशय भवन्तु त्वत्प्रसादात् मे धनधान्यादिविवम्। ॐ विचित्रैरावस्थाय भास्वत्कुलीपशरणये पालोम्यलिङ्गिताङ्गाय सहस्राक्षयमेतव ऐरावत समारूढो भद्रपाणि पुरन्दर शचीपतिश्च धातव्ये नानाभरणभूषितम्। ॐ षोडशकलात्मक चन्द्र इह गच्छ इह तिष्ठ यावत् पूजा करोमि तावत्तं सुस्थिरो भव भव सुप्रसन्नो वरदो भव। आसनं पाद्यम् अर्घ्यं जलं पञ्चामृतं शुद्धोदकस्नानं समम् इदं लेपनं चन्दनम् अविरचूर्णम् अच्युतान् यवान् तिलान् करवीरं सुपूर्णं पुष्पाणि समर्पयामि। चन्द्रमसे नमः। ॐ नमस्तुते निशानाथ लक्ष्मीर्भातर्भो नमस्तुते व्रतं सम्पूर्णता यातु त्वत्प्रसादात् निशापतेः। ॐ वनस्पतिरसदभूतो गन्धाढ्यो गन्ध उत्तमम् आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ महालक्ष्म्यै नमः। धूपं दीपं समर्पयामि। ओम सुमनोहर संपूर्ण दोषनाशाय धूपयं प्रतिगृह्यताम्। ओम शुक्रकाश सहदीप सर्वत्र तिमिरावह। ओम स्वबाह्यमर्यन्तरा ज्योतिर्दीपं दीपं प्रतिगृह्यतां। धूपम् अग्रापयामि दीपं दर्शयामि। ओम महालक्ष्मी नमः। महालक्ष्मी नमः। महालक्ष्मी नमः। ओम इदं ब्रह्ममयं दिव्यं नैवेद्यं विविधं शुभं मया निमित्तं भक्त्या ईप्सितं ते देहि मे इदं पक्वान्नं मिष्टान्नं नैवेद्यं। ओम लक्ष्मी नमः, लक्ष्मी नमः। ओम स्नानादिकं विधाय यत शुद्धि प्रजापते यतदाचमनीयं च महालक्ष्मीर्विधीयताम् आचमनीयं जलं समर्पयामि। ओम महालक्ष्मी नमः। यदत्तं परया भक्तं फलमूलाधिका मया तेन मे सफला प्राप्तिर्भवेत् जन्मनि जन्मनि। फलं नारिकेलोदकं च समर्पयामि। ओम महालक्ष्मी नमः, महालक्ष्मी नमः। ओम मलया चल सम्भूता कस्तूर्या च समन्वितं करोद्वर्धनकं देवी गृहाण परमेश्वरी करोद्वर्धनं समर्पयामि। ओम महालक्ष्मी नमः। ओ अन्तशोधन संयुक्तं लवङ्गैलादि संयुक्तं मुखशोधन रूपेण ताम्बूल प्रतिगृहीतं ताम्बूलं समर्पयामि, ताम्बूलं समर्पयामि। महालक्ष्मी नमः, महालक्ष्मी नमः। क्षमतां मे क्षमायुक्ते सतं दयमायुक्ते अक्षयं सकलं चास्तु अतः शान्ति प्रयच्छ मे द्रव्यं समर्पयामि। ओम महालक्ष्मी नमः, महालक्ष्मी नमः। शशाङ्क करशङ्कासु हिमां कर्पूर पाण्डुर प्रोत्सारय यातु दूरितं चामर वरवल्लमं चामरं व्यजनं च विजयामि। ओम महालक्ष्मी नमः। दर्शनेन त्वमादर्शं नूनं मङ्गलदायक शौर्य सौभाग्य सत्कृते निर्मल ज्ञानदो भव आदर्श समर्पयामि। ओम महालक्ष्मी नमः। ओ काय वाङ्पानसं पापं यत्कृतं जन्म जन्मनि तन्मे नाशयं देवी त्वं प्रदक्षिणा पदे पदे प्रदक्षिणां समर्पयामि, प्रदक्षिणां समर्पयामि, प्रदक्षिणां समर्पयामि। ओम लक्ष्मी नमः। गुह्याति गुह्य गोप्त्रे त्वं गृहाणास मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादं सुरेश्वरी जपं निवेदयामि। लक्ष्मीं नमः, लक्ष्मीं नमः, लक्ष्मीं नमः, लक्ष्मीं नमः। पुको पुको त्यहाँको ती मोमबत्ती कता गयो लिएर आऊ त छोरी, मोमबत्ती। यसो त अब के गर भन्दा म सिकाइदिन्छु। खै एउटा निकाल पहिला। है एउटा वहाँ पर राख। कता? यहाँ? अब त्यहाँ त्यहाँ त्यो प्लास्टिक अलि माथितिर राख्नुपर्छ त। त्यसलाई उतातिर राख्छ। कता? कता राख्नु? औ उतातिर हुनुपर्छ जग्गातिर। ल ल ल यो यो ल तिम्रो हात थिम उतापट्टि राख ल। ल ल ल ए यहाँ समातेर बोल्दैन। औ उतापट्टि राख। हो त्यहाँ राख। अर्को अलि वलतिर राख। अलि वलतिर ऊ आमाको हात थिम। यहाँ होइन वलतिर वलतिर यता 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 होइन यहाँ हो अझ यतै राख। हो त्यहाँ राख। अब अर्को यतापट्टि राख है। हो त्यहाँ थिम। ल हो त्यहाँ थिम राख। फोटो अन्त नि अब फोटो खिच्ने मान्छे भएन अब कसहरू आमाको आमा छैन एउटै आमा छैन तर माथि दुःख गर्न मात्रै जान्नु रहेछ त्यही जान्नु रहेछ। ल यो त्यो बरु तलै झार जानु त्यहाँ तान्ने भनेर माथि भयो त्यो रहन्छ ठाउँै रहन्छ भएन। यहाँ डिस्टर्ब हुन्न त नि। हजुरको काम गर्नु मैले कति भन्न यसले डिस्टर्ब गरिसकेको छ। के भएर सानो सानो के अर्घेला भयो अब अर्घेला अब उतै माथि राख्नु न त्यहाँ पोता हुन्छ नि। अरू यता पूजा भयो कि अरू भयो ल त फुल त राख्नु कि छैन त। त्यो एक घन्टा राखेको थिएन धेरै त छैन धेरै पनि अब तल गएर यसो तारासारामा यसो दिएर आउनु पर्यो। अब पाइला पानी पनि बनाइएन नि अरे। पाइला अब तिनै भयो फेरि अब बनाएका हुन् त। यसो मठा एउटा मठा टाँसौँ न ल्याउनु के टाँस्छस्? यो त छेउको जित्दा अब त्यो मठा लगेर कागज टाँस्ने होइन। फुल छैन फुल लिएर जानु। ओम सरसी जनी। सरोजहस्ते धवलातरं सुगन्धमाल्या शोभे भववति हरिवल्लभे वल्लभे मनुके त्रिभुवन भृते प्रतिकारे प्रसीदायं पुष्पाञ्जलिं समर्पयामि। ॐ लक्ष्म्यै नमः। लक्ष्म्यै नमः। ॐ लक्ष्मी नमः। ॐ विष्णुरक्षै पद्मे च शङ्खे चक्रे तथाम्बरे लक्ष्मी देवी यथासि त्वं मयि नित्य तथा भव। नमस्ते सर्वदेवानां परदेयासि हरिप्रिया यावते स्तोत्रप्रपन्नां सा मे भूयात् दर्शनात्। नमो कमलवासिने नारायणे नमो नमः। कृष्णप्रियाय सततं महालक्ष्मी नमो नमः। पद्मपात्रेण क्षणाभ्यं च पद्मस्थाने नमो नमः। पद्मासनाय पद्मिने वैष्णवे च नमो नमः। सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः। कृष्णभक्तस्थितायै च कृष्णाय नमो नमः। चन्द्रोशोभस्वरूपाय रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेवी महादेवी नमो नमः। नमः वृद्धिस्वरूपाय वृद्धिदाय नमो नमः। नमस्कारं समर्पयामि। लक्ष्म्यै नमः। लक्ष्म्यै नमः। लक्ष्म्यै नमः। स्थैर्यस्तवास्तु मदगेहे लक्ष्मी मङ्गलदायिके सुवर्णरत्नधान्यादि वृद्धिमां सुकरोतु मे। अनुरोधं समर्पयामि। ॐ लक्ष्म्यै नमः। लक्ष्म्यै नमः। ॐ मन्त्रहीनं क्रियाहीनं विधिहीनं तथैव च मया पूजा कृतं पश्चाद्यं परिपूर्णं तदस्तु ते। नमस्कारं समर्पयामि।